श्रीगुरुभ्यो नमः हरिः मम आग्ने वर्चो विहवेष्पस्तु वयन्तेन्धानास्तनुपं पुषेम मह्यन्नमन्तां प्रदिहश्चतस्रस्तयाध्यक्षेण पृतना जयेम मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः

मह्यं यजन्तु मम यानि हव्याकूतिः सत्यामनसो मे अस्तु एनो मानिगाङ्कतमच्च नाहं विश्वे देवासोऽधिवोचता मे देवीषडुर्वीरुणः कृणोत विश्वे देवास इह वीरयद्धम् माहा स्महि प्रजयामातनोभिर्मारधामद्विषते सोम राजन् अग्निर्मन्युम् प्रतिनुदन् पुरस्ताददब्धो गोपाः परिपाहि नस्तम् प्रत्यञ्जोयन्तु निगुतः पुनस्ते मयिषाञ्चित्तम् प्रबुधा विनेशत् धाता धातॄणाम्भुवनस्यजस्पतिर्देवगुंसवितारमभिमातिशाहम् इमं यज्ञमश्वि नो भा बृहस्पतिर्देवाः पान्तु यजमानं यथात् उरुव्यचानो महिषः शर्म पुरु पुरुक्षु स नः प्रजायैहर्यश्वमृडयेन्द्रमानो रीरिषो येन सपद्मा अपते भवन्त्विन्द्राग्निभ्याम वसवो रुद्रा आदित्या उपरिस्पृशं होग्रञ्चेत्तारमधिराजमक्रन् अर्बाञ्जमिन्द्रममुतो हवामहे योगो जिद्धनजिदश्वजिद्यः हिमं नो यज्ञम् विहवे जुहस्वास्य कुर्मो हरिवो